नवग्रहस्तोत्रम् नवग्रहध्यानश्लोकम् आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोहरं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभं क्षीरार्णवसमुद्भवम् क्षीरोदार्णवसम्भवम् नमामि शशिनं सोमं शम्भोर्मकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं तं कुजं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामम् रूपेण प्रतिमं बुधं सौम्यं सौम्य सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभम् बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमृणालाभं दैत्यानं परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीरं चन्द्रादित्यविमर्दनम् सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजः पीडास्तत्कराग्निसमुद्भवः ताः सर्वाः प्रशमं याति व्यासो ब्रूते न संशयः। इति व्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्।